शैलेशदया पात्रं भीभक्त्यादिगुणार्नवं यतीन्द्रप्रणवं वन्दे रम्य जामातरं लक्ष्मीनाथ लक्ष्मीनाथसमारम्भां नाथयामुनमध्य माम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्म व्यामोह तत्तदिराणि अस्मत्कुरोर्भगवतोस्य दयैकसिन्धो रामानुजस्य चरणो शरणं प्रपद्ये माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेकमदन्वयानाम् आद्यस्य न कुलपतेर्वकुलाभिरामं श्रीमस्तदन्वियुगलं प्रणमामि मोत्ना भूतं परश्च महदा भक्तनाथ श्री योगिवाहान् भक्ताङ्गिरेणु परकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् नीला तुङ्गस्तनगि विदति सूक्तमुद्भोग्य कृष्णम् ृतिपदसिरस्तिथमध्यापयन्ति कोचिष्टायां सृजिनि गलितं या बलात्कृत्य भुङ्क्ते गोदातस्यै न भूय भूयये वासु भूयः अन्नवयल्पु न वैयान्दालरवर्त्

கும்பகர்ணனோ தும்புனக்கே பெருந்துயில் தான் தந்தானோ ஆத்தா நுடைய அருங்கலமே ஏத்தமாய் வந்து திரவேலோரெம்பார்